श्री चण्डिका कवचस्य ब्रह्मा ऋषि अनुष्टुप् चामुण्डा देवताङ्गन्यासोक्तमातुरबीजं दिग्बन्धदेवता स्तोत्रं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गतेन जपे विनियोगः। नमश्चण्डिकायै। मार्कण्डेय उवाच जद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां जन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामहं। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तत्शृणुष्व महामुने। प्रथमं शैलपुत्रीं च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रेति महागौरेति चाष्टमं नवमं सिद्धिदात्रिश्च नवदुर्गाः प्रकीर्तिता। उक्तानैतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गते रणे विषमे दुर्गमे चैव भयर्थाः शरणं गताः। न ते संजायते किञ्चित् शुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं न हि यस्य भक्त्या स्तुतानीनं ते संबुद्धिः प्रजायते। ये त्वं स्मरन्ति देवेशि रक्ष्यसे तान् संशय। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वजोगः समन्विता नानाभरणशोभाढ्या नानारत्नप्रशोभिता दृश्यन्ते रथमारूढ़ा देव्यः क्रोध समाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च साङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तनाम भयाय च धारयन्त्यायुधानार्थं देवानां च हिताय वै। नमस्तेऽस्तु महारुद्रे महाघोरपराक्रमे महाबले महास्त्वये महाभयविनाशिनि त्राहि मां देवी दुष्प्रख्य शत्रूणां भयवर्धिनि। प्राच्यं रक्षतु मामेन्द्रियग्निजामग्निदेवता दक्षिणे अवतु वाराही नैऋत्यं खड्गधारिणी प्रातीत्यं वारुणी रक्षते वायव्यं मृगवाहिनी उद्यात्यं पातु कौमारी ऐशान्यं शूलधारिणी ऊर्ध्वं ब्रह्मणि मे रक्षते तथा वैष्णवी तथा एवं दशदिशो रक्षश्चामुण्डा सर्ववाहना जया मे चाग्रत पातु विजया पातु पृष्ठता अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्यातानि रक्ष्य दुर्मामूर्ति व्यवस्थिता मालाधरि ललाटे च भूर्भुवो रक्ष्यते यशस्विनी त्रिनेत्रा च भूर्वमध्ये जमघण्टा च नासिके शङ्खिनी चक्षुषो मध्ये श्रोत्रयोर्दर्वासिनी कपालौ कालिका रक्षते कर्णमूले तु शङ्करी नासिकायं सुगन्धा च उतरष्टे च चर्चिका अधरे चामृतः कला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु च चण्डिका घण्टिकां च चित्रघण्टाश्च महामायाश्च तालुके कामाक्षी चिबुकं रक्षते वाच्य मे सर्वमंगला ग्रीवयं भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिष्कण्ठे नलिकां नलकूबेरी स्कन्दयो खड्गिणी रक्षते बाहु मे वज्रधारिणी हस्तयो दण्डिनी रक्षते दम्बिके चाङ्गुलेषु च नखाकुलेश्वरी रक्षते कुखू रक्षे कुलेश्वरी स्तनौ रक्षन् महादेवी मनसोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नभौ च कामिनी रक्षते गुह्यं गुह्येश्वरी तथा पुतना कामिका मूढ़ं गुदे महिषवाहिनीं कट्यं भगवती रक्षे जानुनी विन्ध्यवासिनीं जङ्घे महाबला रक्त सर्वकामप्रदायिनीं गुल्फयोर्धरणा नारसिंही च पादपृष्ठे तु तेजसा पादङ्गुलेषु च रक्षते पादस्थलवासिनीं नखान्द्रष्टा कराळी च केशंसैव बोधकेशिनीं। रोमकूपेषु कौवारी तुतङ्बागेश्वरी तथा रक्तमदावसमांसन्यस्तमेधांसि पार्वती अस्त्राणि कालरात्रिश्च पितं च मुकुटेश्वरी पद्मावती पद्मकोशकफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेदो सर्वसिन्धुषु शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहंकारमनबुद्धि रक्षन् मे धर्मधारिणी प्राणापानमु तथा व्यानमुदानं च समानकं वज्रहस्ता च मे रक्षते प्राणान् कल्याणशोभना रसे रूपे च गन्धे च स्पर्शे स्पर्शे च जोगिनी सत्त्वं रजस्तमस्तैव रक्षन्नारायणी सदा आयुरक्षित वाराही धर्मं रक्षित वैष्णवी दशः कीर्तिश्च लक्ष्मीश्च धनं विद्यं च चक्रिणी गोत्रमिन्द्राणि मे रक्षते वसुं मे रक्ष चण्डिके पुत्रान् रक्ष्मे महालक्ष्मी भार्यं रक्षतु भैरवी पन्थान सुपथा मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मी विजया सर्वतः स्थिता रक्षाहीनं तु जस्तानं वर्जितं कवचने तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु तदिच्छुभात्मनाहं कवचेनावृत नित्यं यत्र तत्रैव गच्छति तत्र तत्रार्थलाभाश्च विजय सर्वकामिकाः जं जं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्य ते भूतले पुमान् निर्भय जायते मर्त्या संग्रमे सोपराजित त्रैलोक्य तु भवेत् पूज्य कवचनावृत पुमान् इदं तु देव्या कवचं देवनामपि दुर्लभं न पठेत् प्रयतो नित्यं त्रिसन्ध्या सधयान्वित दैविकला भवतस्य त्रैलोक्यस्य पराजित जीवते वर्षगतं साग्र मृत्यु विवर्जिताः नश्यन्ति व्याधाय सर्वे लुप्तविस्फोटकदयाः स्थावरं जङ्गमंश्चैव कृत्रिमं चापि यद्विषम् अभिचारिणि सर्वाणि मन्त्रतन्त्राणि भूतले भूचराः खेचराश्चैव जलजाश्चोपदेशिका सहजा कुलजा माला डाङ्किनी साङ्किनी तथा अन्तरिक्षाचरा घोरा डाङ्किनीश्च महाबला ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताळा कुष्माण्डा भैरवादय नश्यन्ति दर्शनादस्य कवचे हृदि संस्थिते मनोन्नतिर्भवेत् राज्ञस्तेज तेज बुद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जप सप्तसप्ति चण्डी कृत्वा तु कवचं पुरा यावत् भूमण्डलं धते सशैलवनकाननं तावत् तिष्ठति मे दिन्या सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत् शरीरपि दुर्लभं प्राप्नोति पुरुषः नित्यं महामाया प्रसादत लभते परमं रूपं शिवेन सह मोदते शरणागतदीनार्थं परित्राणं परायणे सर्वस्यार्ति हरे देवी नारायणी नमस्तुते।